पूर्वजाय च परजाय च नमो मध्यमाय च पखल्वाय च नमो जघन्याय च भुग्न्याय च नमः शूर्भ्याय च प्रतिसर्चाय च नमो चाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वज्याय च कल्याय च वन्याय च रक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुकेणाय च सुरथाय च नमः शूराय च भवेदिने च विल्मिने च कवचिने च नमो बर्मिणे च परुधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च कृष्णवे च प्रमसाय च नमो निखाङ्गिणे चेकुधिमते च नमस्तीक्ष्णे खवे